ते वर्णे दारु प्रभेदेष्विव मखदनुता दीप्तता शान्ततादि दी। आचार्याख्यादरस्तारणि समनुमिलच्छिष्य रूपोत्तरारण्य आवेदोद्भासितेन स्फुटतरपरिबोधाग्निना दह्यमाणे कर्मालीवासना तत्कृत तनुभुवनभ्रान्ति कान्तारपूरे दाह्या भावेन च विरते त्वन्मयि कल्ववस्ता एवं त्वत् न्यो न किलु निखिलक्लेशकानि रूपायो नैकान्तात्यन्तिकास्ति कृषिवद गद षड् दुर्वैकल्यैरकल्या अपि कल्या पतास्तत् फलान्यप्यवाप्ता मत्ता स्वाम् विस्मरन्तः प्रसजति पतनि यान्त्यनन्तान् विषादान् त्वल्लोकादन्यलोक क्वनुभयरहितो यत्परार्दयन्ते त्वद्भीतः सत्य न सुख पद्मभूः पद्मनाभ एवम्भावे त्वधर्मार्जित बहु का कथा नारकाणां तन्मे त्वं चिन्धि बन्धं वरद कृपण बन्धो कृपापूरसिन्धो यातात्या त्वन्मयस्यैव किमन विभो वस्तु बन्ध मोक्षौ माया विद्या तनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौतौ बद्धि जीवद्विमुक्तिं गतवती च बिदा तावति तावदेको भुङ्क्ते देखद्रुमस्तो द्रुमस्थौ विषय सान्ना परो निर्व्यतात्मा जीवन्मुक्त विदमिति वचसा किं फलम् दूर दूरे तन्नामाशुद्ध बुद्धे न च लघु मनस शोधनम् भक्ति तन्मे विष्णो कृषिष्ठा त्वयि कृत सकल प्रार्पणम् भक्तिभारम् येन स्यामशु किञ्चित् गुरुवचनमिल त्वत् प्रबोधस्त्वदात्मा न्यपीह प्रयतितमनसस्त्वान्न जानन्ति केचित् कष्टं वन्द्यश्रमास्ते चिरतरमिख गां बिभ्रती निष्प्रसूतिं यस्यां विश्वाभिराम सकलमलकरा दिव्यलीलावताराः सच्चित् सान्द्रं च रूपं तव न निगदितं तान्न वाचं ब्रियासं यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् एवञ्चानन्यभावदनुभजनमेवाद्रिये चैद्यवैरिन् त्वल्लिङ्गानां त्वद्री प्रिय जन सदसां दर्शनस्पर्शनादिके भूयान्मे त्वत्प्रपूजा नतिनुति गुणकर्मानुकीर्त्यादरूपे यद्यल्लभ्येत तत्तत् समुपकृतं देवदासोऽस्मितेऽहम् त्वद्गे भवतु मम मुकुर्कर्मणि यमेव सूर्याग्निब्राह्मणात्मादिशो लतुर्बाहुमारादये त्वां त्वत्प्रेमार्द्रत्वरूपो मम सततमभिष्यन्दता भक्तियोगः ऐक्यन्ते दानकोमव्रतनियमतपः साङ्ख्ययोगैर्दुरापम् त्वत्सङ्गेनैव गोप्यः किल सुकृतितमः प्रापुरानन्दसान्द्रम् भक्तेष्वन्येषु भूयस्वपि बहु మనుషీ భక్తిమే వత్మాసే ద్భక్తి వృయయ హరగదా కృష్ణవాతయేష శ్రీహరే నమక గోపిణ స్మరణం గోవింద గోవింద